श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनाथ महाराज की जय। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नमो नमः सद्गुरुभ्यो नमो नमः। नमो नमः सद्गुरुभ्यो नमो नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतिथितीर्षतां तमोऽन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम्। योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यो विष्णुरातममुमुचते कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम् एतस्मादपरं किञ्चित् मनःशुद्ध्येन विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत् ज्ञानवैराग्यसम्पूर्णान् हरिभक्तिपरायणान् पूर्वाचार्यातहं वन्दे सम्प्रदायप्रवर्तकान् भगवन्नाम साम्राज्य लक्ष्मी सर्वस्वविग्रहं श्रीमद्बोधेन्द्र योगीन्द्र देशिकेन्द्रम् उपास्महे। कलिकालोचितं धर्मं नाम संकीर्तनात्मकं निर्णेतुमवतीर्णं तं प्रेमिकं सद्गुरुं भजे। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्तेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषिभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखात् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनाथ महाराज की जय। Welcome everyone. Thanks for adjusting the timing. Okay, so since we have a small group here, you can just volunteer. I think we need 6 people anyways, right? So we'll do the review from 2.9, 12 to 32, one person can do, and then 33 to end. Okay, so Sindhuji, you want to do one? Okay, Madhu, okay. Sindhuji, you want to do the first one? You can do from 12 to 32. Okay. Okay, Anand said he wants to do because I did last time. Okay. We 12 to 12. Yeah, that Brajishnubhir. Yes. Adu mute lagge. Brajishnubhiryapadito virajate लसद्विमानावलिभिर्महात्मनां विद्योदानप्रमदोत्तमादिभिः अभ्रावलिभिर्यदा नभः श्रीर्यत्र रूपिण्यरुगाय पादयोः करोति मानं बहुधा विभूतिभिः प्रङ्घं
श्रिताया कुसुमाकरानुगैः विगीयमाना प्रियकर्म गायति ददर्श तत्राखिल सत्त्वदाम्पतिं श्रियपदिं व्यक्तिपदिं जगत्पदिं सुनन्दनन्द प्रबलार्हणादिभिः स्वपार्षद मुख्यस्वरिसेविदं विभुं भृत्यप्रसादामुद्रगासवं प्रसन्नहासारुणलोचनाननं किरीटिनं कुण्डलिनं चतुर्भुजं पीताम्बरं वक्षसि लक्षितं श्रिया अध्यर्हणीयासनमास्थितं परं वृतं च दुष्षोडश पञ्चशक्तिभिः युक्तं भगे युक्तं भगे स्वैरितरत्र चाद्रुकैः त्वयेतामन् The third line, that particular word, swair itaratra. स्वैरितरत्र Swair itaratra. Ritaratra. Okay. Yeah, I mean, if you want to break it, you can break it that re into ir and e. It'll be easier if you want to. So it becomes yuktam bhagai swair itaratra chadruvaihi. युक्तं भगे स्वैरितरत्र चाद्रुवैः स एव दामन् रममाणमीश्वरम्. Rajesh, correct? Yeah, correct, yeah. तद्दर्शनाह्लादपरिप्लुदान्तरो हृष्यत्तनुप्रेम पराश्रुलोचनः ननाम पादाम्बुजमस्य विश्वदृङ्ग सृग यत्पारमहस्तेन पदादिगम्यते तं प्रीयमाणं समुपस्थितं तदा प्रजाविसर्गे निशशासनार्हणं बभाष ईषत्स्मितशोचिषा गिरा प्रियं प्रियं प्रीतमनः करे स्पृशन् The fourth line, priya priyam. प्रिय प्रियं Yeah. प्रियं प्रीतमनः करे स्पृशन् श्रीभगवानुवाच त्वयाहं तोषितः सम्यक् वेदगर्भसि सृष्ट्या चिरं हृदेन तपसा दुस्तेषः कूढयोगिना वरं वरय भद्रं ते वरेशमाभिवाञ्छितं ब्रह्मन् श्रेय परिश्रामः पुंसो मद्दर्शनावधिः मनीषितानुभावोऽयं मम लोकावलोकनं यदुपसृत्य रहसि चकिर्तः परमं तपः प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् आत्माहं तपसो नग सृजामि तपसे वेदं ग्रसामि तपसा पुनः बिभर्मि तपसा विश्वं वीर्यं मे दुश्चरं तपः. ब्रह्म उवाच भगवन् सर्वभूतानाम् अध्यक्षो वस्थितो गुहा वेदस्य प्रतिरुद्धेन प्राज्ञानेन चिकीर्षितं तदा विनादमानस्य नाथनाथाय नाधितं परावरे यदा रूपे जानीयां ते त्वस्वरूपिणे जानीयां ते त्वरूपिणः यदात्ममायायोगेन नानाशक्त्युपब्रंहितं विलुम्बन् विसृजन् गृह्णन् बिभ्रदात्मानमात्मना क्रीडस्य मोघसङ्कल्प ऊर्णनाभिर्यदोर्नुते तदा त्वद्विषयां देहि मनीषा मयि माधव. At the end of that first line, we added a visarga, that sankalpaha, we added a visarga there, okay? क्रीडस्य मोघसङ्कल्पः ऊर्णनाभिर्यदोर्नुते भगवच्शिक्ष्यते शिक्षितमहं करवाणि ह्यदितः नेहमानप्रजासर्गं भदेयं यदनुग्रहात् यावत् सगा सख्युर्वेक्षते कृतः प्रजाविसर्गे विभजामिनो भोजनम् अविक्लवस्ते कर्मणि स्थितो मामे सन्नद्ध मधोजमानिनः. श्रीभगवानुवाच ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गं च ग्रहाणं कथितं मया
यावानहं यदा भावो यद्रूपगुणकर्मकः तदेव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अहमेव Switch there. I think from 32 Madhu is doing. Oh, sorry, one more. Sorry, sorry, my bad. One more. Yeah, then switch. अहमेवासमेवाग्रे नान्यद्यत् सततः परं पञ्चादहं यदेतच्च यो वशिष्येत सोऽस्म्यहम् उदेत्तं यत् प्रदीयेत न प्रदीयेत सात्मनि तद्विद्यात् आत्मनो मायं यदा पाशो यदा दमक यदा माहन्ति भूतानि भूतेषु शावशेष्वनु प्रविष्टान्यप्रविष्टानि तदा तेषु न तेष्वहम् एतावदेव जिज्ञास्यं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा एतन्मदं समादिष्ट परमेन समाधिना भवान् कल्पविकल्पेषु न विमुख्यति कद्चित् श्रीशुक उवाच सम्प्रदिश्यैवमजनो जनानां परमेष्टिनं पश्यतस्तस्य तद्रूपम् आत्मनो निरुणद्धरिः अन्तर्हितेन Sorry, and the last word, nyarunadharihi. आत्मनो निर्नुनद्धरिः अन्तर्हितेन्द्रियार्थाय हरये विगिताञ्जलिः सर्वभूतमयो विश्वं सदर्जेतं ससर्जेतं सबूर्ववत् प्रजापतिर्धर्मपदिः एकता नियमान् भद्रं प्रजानाम् अन्विच्छन् आदिष्टस्वार्थकाम्यया तं नारदप्रियतमो रिक्तादानम् अनुव्रतः शुश्रूषमाणशशीलेन प्रष्ट्रयेण तमेन च मायां निविदिशन् विष्णोः मायेशस्य महामुनिः महाभागवतो राजन् पितरं पर्यदोषयत् दुष्टं निशाम्य पितरं लोकानां बिर्बिदामहं देवर्षित् परिबप्रच्छ भवान् यन्मानुपृच्छति तस्माइदं भागवतं पुराणं दशलक्षणं प्रोक्तं भगवता प्राग प्रीतपुत्राय भूतकृत् नारद प्रागमुनये सरस्वत्यास्तडे नृप ध्यायते ब्रह्म परमं व्यासायाम् इद तेजसे यदुदागं त्वया पुष्टो वैराजात् पुरुषादितं यदासीत् तत् उपाख्यास्ये प्रश्नान् अन्यां च कृत्स्नशः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे नवमोऽध्यायः श्रीहरये नमः दशमोऽध्यायः श्रीशुक उवाच अत्र सर्गो विसर्गश्च स्थानं भूषणम् उदयः मन्वन्त्रे शानुकदा निरतु मुक्तिराश्रयः दशमस्य विशुद्ध्यार्थं नवानाम् इह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन साञ्जसा भूतमात्रेन्द्रियधियां जन्मसर्गहुदाहृतः ब्रह्मणो गुणवैषम्यात् विसर्गपौरुषस्मृतः स्थितिर्वैकुण्ठविजयः भूषणं तद अनुग्रहः मन्वन्त्राणि सद्धर्मः उदयकर्मवासनाः अवतारानुचरितं हरेशास्यानुवर्तिनाम् सदाम् ईश कदा प्रोक्ताः नानाख्यानो ब्रह्महिताः निरादोष्यानुशयनम् आत्मानः सगशक्तिभिः मुक्तिर्हिद्वान् यदा रूपं स्वरूपेण व्यवस्थितिः And the first line, nirodho.
निरौतोऽस्यानुशयनम् Atmanas, I think Atma, you said Atmanas Sakashakti. Okay. निरोधोऽस्यानुशयनम् आत्मनः सगशक्तिभिः मुक्तिर्हिद्वान् यदा रूपं स्वरूपेण विवस्थितिः आभासश्च निरोधश्च यदशात्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्दयते योऽध्यात्मिकोऽयं पुरुषः सोऽसा एवादिदैविकः यस्तत्रो भयविच्छेदक पुरुषो यादिभौतिकः. Very good. Okay, so I think I was trying to see if we can finish this chapter today. So I will hold off on the meaning. We have about 7, 8 to 51, about 40 to 43 stanzas, right? So we'll try to complete this today. Okay, so who wants to volunteer for the first half? Okay, Priya, Arun, and Sindhu. I can do, Rajesh. Sure. We can do second, Sriram, okay? Sorry, okay. Okay, so we'll start at 9. एकम एकतरा भावे कमा यथा नोपलभामहे तृतयं तत्र यो वेद कमा स आत्मा स्वाश्रयाश्रयः. एकमेकतरा भावे यदा नोपलभामहे तृतयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः. Do you want to go first? Yeah, go Am I ahead. doing? Yeah, doesn't matter. Priya can do first. Yeah, doesn't matter. Either Okay. of you. एकं एकतरा भावे यदा नोपलभामहे तृतीयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः. एकं एकतरा भावे यदा नोपलभामहे तृतीयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः. एकमेकतरा भावे यदा नो बलभामहे हृदयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः. एकमेकतरा भावे यदा नो बलभामहे हृदयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः. पुरुषोण्ढं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनोयनम. So up to that it's together, it will be easy to break at that im there. So atmanoyanam anvichanna. So it's a double n, so we're going to break it. First put the in. Atmanoyanam anvichanna, comma. Next word will start with the a. Aposrakshi shuchish shuchihi. Little bit of a itch and a sharp tongue twister there. पुरुषोण्ढं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनोयनम् अन्विच्छन् अपोस्राक्षीच्छुचिः. पुरुषोण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनोयनम् अन्विच्छन् अभोस्राक्षीच्छुचिः. पुरुषोण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनोयनम् अन्विच्छन् अपोस्राक्षीच्छुचिः. पुरुषोण्डं निर्भिद्य यदासौ स विनिर्गतः आत्मनोयनमन्विच्छन् अभोस्राक्षीश्चुजिः. पुरुषोण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनोयनमन्विच्छन् अभोस्राक्षीश्चुजिः. तास्ववात्सीत् स्वसृष्टासु सहस्र परिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः. तास्ववात्सीत् स्वसृष्टासु सहस्र परिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः.
सृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदा पुरुषोद्भवाः सृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदा पुरुषोद्भवाः स्ववात्सृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदा पुरुषोद्भवाः स्वसृष्टासु सहस्रपरिवत्सरान् तेन नारायणो नाम यदा पुरुषोद्भवाः द्रव्यं कर्म च कालश्च मम स्वभावो जीव एव च यद अनुग्रहतस् if you want to break it that यद अनुग्रहतस् सन्ति कम न सन्ति यदुपेक्षया द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यद अनुग्रहतस् सन्ति न सन्ति यदुपेक्षया द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यद् अनुग्रहतः सन्ति न सन्ति यदुपेक्षया द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यद् अनुग्रहतः सन्ति न सन्ति यदुपेक्षया द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्वम् अन्विच्छन् you can break it that नानात्वम् अन्विच्छन् कॉमा योग तल्पात् समुत्थितः वीर्यं हिरण्मयं देवो कॉमा मायया व्यसृजत् त्रिधा एको नानात्वम् अन्विच्छन् योग तल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत् त्रिधा समुद्धितः वीर्यं हिरण्मयं देवो मायया व्यसृजत् त्रिधा एको नानात्वमन्विच्छन् योगतल्पात् समुद्धितः वीर्यं हिरण्मयं देवो मायया व्यसृजत् त्रिधा एको नानात्वमन्निच्छन् योगदल्पात् समुद्धितः वीर्यं हिरण्मयं देवो मायया व्यसृजत्रुधा एको नानात्वमन्विच्छन् योगदल्पात् समुद्धितः वीर्यं हिरण्मयं देवो मायया व्यसृजत्रुधा अधिदैवम् अथाध्यात्मम् so you can be breaking at both of those अधिदैवम् अथाध्यात्मम् comma next word will start with the अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं comma त्रिधा भिद्यत तच्छृणु Rajeshi, the first Adi Deivam or Thaivam? दैवम् DH. No, it's the first da. So the dai. Okay. It's dai, D-A-I, daivam. Okay. Thank you. अधिदैवमताध्यात्मम् अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अतिदैवम् अताध्यात्मम् अधिभूतमतिर्प्रभुः यतैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु. The second line, adibhutam iti. Bhutam iti. Atibhutamiti prabhudan. Yeah, correct. I think you didn't say the me, you said ma, so this one. Oh, okay. Sorry. Adidaivam atadhyatmam adibhutamiti prabhuhu yataikam paurusham viryam
त्रिधा भिद्यत तत्शृणु पकटसरण Yeah. अधिदैवमताध्यात्मम् अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यदत्तच्छृणु अधिदैवमताध्यात्मम् अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यदत्तच्छृणु Antash sharira akashat, purushasya vicheshtatah ojas saho balam jagnye, tatah prano mahanasuhu. अंतःशरीर आकाशात् पुरुषस्य विचेष्टतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः अन्तःशरीर आकाशात् पुरुषस्य विशेषतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः अन्तःशरीर आकाशात् पुरुषस्य विशेषतः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः अन्धशरीर आकाशाद् पुरुषस्य विजेष्टदः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः अन्धशरीर आकाशाद् पुरुषस्य विजेष्टदः ओजस्सहो बलं जज्ञे ततः प्राणो महानसुः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तं अपानन्ति, you can break it that ma, अपानन्तं अपानन्ति, नरदेवमिवानुगाः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तम् अपानन्ति नरदेवमिवानुगाः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तम् अपानन्ति नरदेवमिवानुगाः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तम् अपानन्ति नरदेवमिवानुगाः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्दमपानन्ति नरदेवानुगाः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्दमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपता क्षुत trid. So that that is there, we're going to break it, id and the a. So क्षुत trid, antara jayate prabhoh pipasato jakshatascha, prang mukham nirabhidyata. प्राणेन क्षिपता क्षुत्रिड अंतरा जायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत प्राणेन क्षिपता क्षुद्रिड त्रिड या इड क्षुद्रिड अन्तरा जायते प्रभोः पिपासतो जक्षतश्च प्राङ्मुखं निरभिद्यत प्राणेन क्षिपता क्षुद्रिड अन्तरा जायते प्रभोः पिपासतो जक्षुतश्च प्राङ्मुखं निरभिद्यत प्राणेन क्षिपदा क्षुत्रिड अन्तरा जायते प्रभोः पिपासतो जक्षतश्च प्रामुखं निरभिद्यत प्राणेन क्षिपदा क्षुत्रिड अन्तरा जायते प्रभोः पिपासतो जक्षतश्च प्रामुखं निरभिद्यत मुखतस्तालु निर्भिन्नं, जिह्वा तत्रोपजायते ततो नानारसो जज्ञे, जिह्वया योधिगम्यते. मुखतस्तालु निर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे, जिह्वया योधिगम्यते. मुखतस्तालु निर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योधिगम्यते.
मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते Bibakshor mukatho. Some books have mukatha. If you have mukatha, just change it to mukatho. Vivakshor mukatho bhumno, comma. Vannir vag vyahritam tayoho. Jale vai tasya suchiram, comma. Nirodhas samajayata. Vivakshor mukatho bhumno. Vannir vag vyahritam tayoho. Jale vai tasya suchiram. Nirodhas samajayata. विवक्षोर्मुखतो भिन्नं तस्मिर्वाग्व्याहृतं तयोः जले वै तस्य सुचिरं निरदोषमजायत Nirodhas. Last line. निरोधसमजायत विवक्षोर्मुखतो भूम्नो वाग्निर्वाग्व्याहृतं तयोः जले वै तस्य सुचिरं निरोधसमजायत विवक्षोर्मुखतो भूम्नो वह्निर्वाव्याहृतं तयोः जले वै तस्य सुचिरं निरोधः समजायत विवक्षोर्मुखतो भूम्नो वह्निर्वाव्याहृतं तयोः जले वै तस्य सुचिरं निरोधः समजायत नासिके निरभिद्येताम, comma. दो धूयति नभस्वति, short e. तत्र वायुर गंध वहो, comma. घ्राणो नसि जिघृक्षतः, जिघृक्षतः. नासिके निरभिद्येताम दो धूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो नसि जिघृक्षतः. नासिके निरभिद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो न सिद्धिसुच्यतः नासिके निरभिद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो न सिद्धिसुच्यतः नासिके निरभिद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो नसि जिघृक्षतः नासिके निरभिद्येतां दोधूयति नभस्वति तत्र वायुर्गन्धवहो घ्राणो नसि जिघृक्षतः यथात्मनि निरालोकम, put a im there, comma. Next word will start with the a. Atmanam cha didrukshatah nirbhinne hekshini tasya, comma. Jyotish chakshur gunagrahah. यथात्मनि निरालोकम आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः. So we'll remove the ra, put a visarga and comma, ऋषिभिः. Next word will start with the a. Atmanas taj jigrkshatah
कर्णौ च निरभिद्येतां कम दिशश्रोत्रं गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिघृक्षतः कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तद्विवृक्षतः कर्णौ च निर्भिद्येताम् ईशश्रोत्रं गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तद्विवृक्षतः कर्णौ च निरभिद्येताम् ईशश्रोत्रं गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिघृक्षतः कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिघृक्षतः कर्णौ च निरभिद्येतां दिशश्रोत्रं गुणग्रहः वस्तुनो मृदु काठिन्य पुट प्लस लघु गुर्वोष्ण शीततां जिगृक्षतस्त्वं निर्भिन्नाः because we are pausing there we'll add a visarga निर्भिन्नाः तस्यां रोम महीरुहाः तत्र चांतर बहिर्वातः that is there put a visarga comma vatah त्वचा लब्ध गुणो वृतः. So this word jigrikshataha, which is kind of coming in multiple places. This is just talking about how the various things are forming because the Bhagavan, his desire to do something. So because he desired that people should be able to experience smell, the concept of smell and the sensory organs of smell and and the gods who drive the perception of smell are all getting created. So that Jijikshaksha is referring to the desire to do something. That's why we have the smell and the nasi and then chakshur, eyes and all of those are coming. Just talking about the desire there. वस्तुनो मृदु काठिन्य लघु गुर्वोष्ण शीततां जिगृक्षतस्त्वं निर्भिन्नाः तस्यां रोम महीरुहाः तत्र चान्तर्बहिर्वातः त्वचा लब्ध गुणो वृतः वस्तुनो मृदु काठिन्य लघु गुर्वोष्ण शीततां जिगृक्षतस्त्वं निर्भिन्नाः तस्यां रोममहीरुषाः तत्र चान्तर्बहिर्वातः त्वचालब्धगुणो वृतः वस्तुनो मृदु काठिन्यलघुपूर्वोष्णशीतसां जहृतस्त्वं निर्भिन्नाः तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचालब्धगुणो वृतः. The second line, Priya, first word you just said jagr, it's jigr. Okay. Shatas. Okay. वस्तुनो मृदगाढिन्यल्लघुगुर्वोष्णशीततां जिगृक्षतस्त्वं निर्भिन्नाः तस्यां लोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचालब्धगुणो वृतः वस्तुनो मृदगाढिन्यल्लघुगुर्वोष्णशीततां जिगृक्षतस्त्वं निर्भिन्नाः तस्यां लोममहीरुहाः तत्र चान्तर्बहिर्वातः त्वचालब्धगुणो वृतः हस्तौ रुरुहुतस्तस्य नाना कर्म चिकीर्षया तयोस्तु बलम इन्द्रश्च आधानम उभयाश्रयम्. You can break it that mu आधानम उभयाश्रयम्. हस्तौ रुरुहुतस्तस्य नाना कर्म चिकीर्षया तयोस्तु बलमिन्द्रश्च आधानम उभयाश्रयम्. हस्तौ रुरुहुतस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रश्च आदानम् उभयाश्रयम्.
हस्तौ रुरुहुतुस्तस्य नानाकर्मचिकीर्षया तयोस्तु बलमिन्द्रस्य आधानम् उभयाश्रयम् Sorry, I might have said it wrong too. Ruru Hatus Tasya. रुरुहुतः சொல்லிட்டேன்ல रुरुहतुस्तस्य ओके सारी हस्तौ रुरुहतुस्तस्य हस्तौरुरुहदुस्तस्य नानाकर्मजिगीर्षया तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम् हस्तौरुरुहदुस्तस्य नानाकर्मजिगीर्षया तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम् Gatim Jigishatah Padau, comma, Ruruhatebhi Kamikam, that word will come together. Padbyam Yajñas Swayam Havyam, comma, Karmabih Kriyate Nribihi. Gatim Jigishatah Padau, Ruruhatebhi Kamikam, Padbyam Yajñas Swayam Havyam, Karmabih Kriyate Nribihi. गतिं जिगीषतः पादौ रुरुहातेऽभि कामिकां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः गतिं जिगीषतः पादौ रुरुहातेऽभि कामिकां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः गदिं जिगीषदः पादौ रुरुहादेभिगामिगां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः गदिं जिगीषदः पादौ रुरुहादेभिगामिगां पद्भ्यां यज्ञस्वयं हव्यं कर्मभिः क्रियते नृभिः निरभिद्यत शिशनो वै, comma, Prajananda Mritharthinah. One word, cannot break it. It's Prajananda Amrita Arthinah. 3 words there. Upasta Asit Kamanam, comma, Priyam Tadubhayashrayam. Nirabhidyata Shishano Vai Prajananda Mritharthinah. Upasta Asit Kamanam Priyam Tadubhayashrayam. निरभिद् ராஜேஷ் சிஷ்ணோ வைன்னு இருக்கு Shishno. சிஷ்ணு Yeah, நான் என்ன சொன்னேன்? சிஷனோ வைன்னு Oh, சொன்னேன் sorry, my bad then. Shishnova only. Nirabhidyata Shishnova. निरभिद्यत शिष्णो वै प्रजानन्दामृतार्तिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् निरभिद्यत शिष्णो वै प्रजानन्दामृतार्तिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् निरभिद्यदशिष्णो वै प्रजानन्दामृतार्थिनः उभस्त आसीत् कामानां प्रियं ददुभयाश्रयम् निरभिद्यदशिष्णो वै प्रजानन्दामृतार्थिनः उभस्त आसीत् कामानां प्रियं ददुभयाश्रयम् Uttisrikshor dhatu malam, comma, nirabhidyata vai gudam, tatah payus tato mitraha, we'll add a visarga because you're putting a comma there, mitraha, utsarga ubhayashrayah. Uttisrikshor dhatu malam, nirabhidyata vai gudam, tatah payus tato mitraha, utsarga ubhayashrayah. उत्तिसृक्षोर्धातुमलं निरभिद्यत वैभूतं ततः पायुस्ततो मित्रः उत्सर्ग उभयाश्रयः उत्तिसृक्षोर्धातुमलं निरभिद्यत वैभूतं ततः पायुस्ततो मित्रः उत्सर्ग उभयाश्रयः उत्सिसृक्षोर्धातुमलं निरभिद्यत वैगुदं तदपायुस्तदो मित्रः उत्सर्ग उभयाश्रयः उत्सिसृक्षोर्धातुमलं निरभिद्यत वैगुदं तदपायुस्तदो मित्रः उत्सर्ग उभयाश्रयः Asisrito pura
puryaha. Again, we'll add a visarga, we put a comma, puryaha. Nabhi dvaram apanatah tatrapanas tato mrityuhu, comma. Pritaktvam ubhayashrayam. You can break it that ma. Pritaktvam ubhayashrayam. Asisripso purah puryaham nabhidvaramapānatah tatrāpānastato mrityuhu pritaktvam ubhayashrayam. आसिसृप्तो पुरः पुर्याः नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उपाश्रयम् The last word, sorry. Ubhayashrayam. उभयाश्रयम् sorry आसिसृप्तो पुरः पुर्याः नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वम् उभयाश्रयम्. In the last word, Priya, the first part of it, pritaktvam. पृथक्त्वं சொல்லிட்டேனா पृथक्त्वம் தான் இல்லையா? Yeah, pritaktvam ubhayashrayam. Okay, पृथक्त्वम् उभयाश्रयम्. पृथक्त्वम् उभयाश्रयम्. आसिसृप्तो पुरपुर्याः नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वमुभयाश्रयम्. आसिसृप्सो पुरपुर्याः नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथक्त्वमुभयाश्रयम्. Aditsor anna pananam, that ma will break it. Aditsor anna pananam, comma, asan kukshiyantra nadayah nadhyas samudrascha tayoho. So that is there, we put a visargan comma, tayoho tushtif pushtis tadashraye. Aditsorannapananam asan kukshyantranadayah nadhyas samudraschatayoho tushtif pushtis tadashraye. आदित्योर् अन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राक्षदयोः तुष्टिः पुष्टिस्तदाश्रये. आदित्योर् अन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राक्षदयोः तुष्टिः पुष्टिस्तदाश्रये. आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये. आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रनाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये. Nidhi dhyasor atma mayam. If you want to break it, that ra dhyasor atma mayam, comma, hridayam nirabhidyata tato manas tatash chandraha, comma, sankalpah kama evacha. Nidhi dhyasor atma mayam hridayam nirabhidyata tato manas tatash chandraha sankalpah kama evacha. निदिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च. निदिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च. निदिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च. निदिध्यासोरात्ममायां हृदयं निरभिद्यत ततो मनस्ततश्चन्द्रः सङ्कल्पः काम एव च. Twak charma mamsa rudhira, put a plus, medho majjasti dhatavah, so that entire line is together. Bhumyap
तेजो मयास् सप्त, प्राणो व्योमाम्भु वायुभिः। त्वक्चर्म मांसरुधिरमेदो मज्जास्ति धातवः, भूम्यप्तेजो मयाः सप्त, प्राणो व्योमाम्बुवायुभिः। त्वक्चर्ममांसरुतिरमेदो मज्जास्ति धातवः, भूम्यप्तेजो मया सप्त, प्राणो व्योमाम्भुवायुभिः। त्वक्चर्ममांसरुधिरमेदो मज्जास्ति धातवः, भूम्यप्तेजो मया सप्त, प्राणो व्योमाम्भुवायुभिः। त्वक्चर्म मांसरुधिरमेदो मज्जास्ति धातवः, भूम्यप्तेजो मया सप्त, प्राणो व्योमाम्बुवायुभिः। त्वक्चर्म मांसरुधिरमेदो मज्जास्ति धातवः, भूम्यप्तेजो मया सप्त, प्राणो व्योमाम्बुवायुभिः। We're halfway through, so we'll switch. Amuchichi, you can be a student, and Sriram. Gunatmakani. So that means Gunatmakani Indriyani. 2 words there, but that's why it becomes a long E there. Gunatmakani Indriyani, Bhutadi Prabhava Gunaha, Manas Sarva Vikaratma, Buddhir Vijnana Rupini. गुणात्मकानि इंद्रियाणि भूतादि प्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञान रूपिणी। गुणात्मकानि इंद्रियाणि भूतादि प्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञान रूपिणी। गुणात्मकानि इंद्रियाणि भूतादि प्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञान रूपिणी। गुणात्मकानीन्द्रियाणि भूतादि प्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञान रूपिणी। गुणात्मकानीन्द्रियाणि भूतादि प्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञान रूपिणी। एतत् भगवतो रूपं, स्थूलं ते व्याहृतं मया मह्यादिभिः, चावरणैः. So the r that is there, first put a visarga comma, chavarnaihi, next word will start with the a. Ashtabhir bahiravrtam. एतद् भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम्। एतद् भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम्। एतद् भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम्। एतद् भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम्। एतद् भगवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैः अष्टभिर्बहिरावृतम्। अतः परम सूक्ष्मतमम, that second ma will break it in सूक्ष्मतमम, next word will start with the avyaktam nirvisheshanam anadi madhya nidhanam, nityam vang manasah param. अतः परम सूक्ष्मतमं अव्यक्तं निर्विशेषणं अनादिमध्य निधनं नित्यं वाङ् मनसः परम्। अतः परं सूक्ष्मतमं अव्यक्तं निर्विशेषणं अनादिमध्य निधनं
नित्यं वाङ्मनसः परम् अधः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् அதः பரம் ராஜேஷ் அது ரெண்டு தாவா ஒரு தாவா சூக்ஷ்மதம்மா சூக்ஷ்மததம்மா Sukshmatamam. One ta, two ma. Sukshmatamam. சூக்ஷ்மதமாய் ஓகே அதः பரம் சூக்ஷ்மததம் அவ்யக்தம் நிர்விசேஷணம் அநாதிமத்யநிதனம் நித்யம் வாங்மனசः பரம் நீங்க வந்து அந்த word you're saying sukshma tatam, you are saying it sukshma tamam. சூக்ஷ்மதமாய் ஓகே அதः பரம் சூக்ஷ்மதமம் அவ்யக்தம் நிர்விசேஷணம் கரெக்டா சார் ராஜேஷ் Yeah, correct. Yeah. அநாதிமத்யநிதனம் நித்யம் வாங்மனசः பரம் Amuni long e bhagavat rupe, comma maya te anuvarnite ubhe api na grinnanti, comma maya srishte vipaschitah. Amuni bhagavat rupe maya te anuvarnite ubhe api na grinnanti maya srishte vipaschitah. अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विभश्चितः अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विभश्चितः अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विभश्चितः अमुनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विभश्चितः स वाच्य वाचकतया, comma भगवान ब्रह्म रूप धृक् नाम रूप क्रिया धत्ते, comma स कर्मा कर्मकः परः. So स कर्म अकर्म, two words joined together. स कर्मा कर्मकः परः. स वाच्य वाचकतया भगवान ब्रह्म रूप धृक् नाम रूप क्रिया धत्ते स कर्मा कर्मकः परः. स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया दत्ते स कर्मा कर्मकः परः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया दत्ते स कर्मा कर्मकः परः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नाम रूप क्रिया तत्ते स कर्मा कर्मकः परः स वाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नाम रूप क्रिया तत्ते स कर्मा कर्मकः परः. The next four stanzas 37, 38, 39, 40, you're going to have see multiple names which are coming. All it is telling is each of them, whether it be Brahma, it be the Manus, or it be the demigods like Indra, Varuna, or it be the rishis, the Bhrigu, Vasishta, Vyasa, all of them, the people who are there in the Siddha Loka, people who are there in, the Gandharvas who are there, the Charanas, all the various gods, demigods who are there in the various planetary levels, and all the animals we see, animals which are born from eggs, animals which are born through, birth like mammals. He says all of these various combinations are all made with the same Lord, and they all take those births depending on their past karma. Based on that, they get different bodies. That's what you're going to see all those names come up in the next four stanzas. So, Prajapatin, Manun, Devan, comma. So the Nr that is there, we're going to break it, put it in Devan, comma. Next one will start with the R. Rishin, Pitr, Ganan, Pritak, Siddha, Charana, Gandharvan, comma. Vidyadhrasura, Vidyadhara, Asura, Vidyadhrasura, Guhyakan. Prajapatin, Manun, Devan, Rishin, Pitr, Ganan, Pritak, Siddha, Charana, Gandharvan, Vidyadhrasura, Guhyakan.
प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याद्रासुरगुह्यकान् प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारणगन्धर्वान् विद्याद्रासुरगुह्यकान् Rajesh Rajesh, ji, is it Vidyathasura or Vidyadhra? Vidyadhrasura. Dhra. Yeah. Dhra. Good. प्रजापतिन् मानु देवान् ऋषीन् पितृगणान् पृथक् सिद्धसारणगन्धर्वान् विद्यात्रासुरगुह्यकान् On the first line, Manun Devan. Second word. प्रजापतिन् मनुन् देवान् ऋषीन् पितृगणान् पृथक् सिद्धसारणगन्धर्वान् विद्यात्रासुरगुह्यकान्. So that means that question, so I don't know context of you asking. I don't know if you have a different word. The people are called as Vidyadharas. Okay, Vidyadhara is the name of the beings, but the Vidyadhara and Asura, they are joining it together in this Sandhi. That's why it's Vidyadhrasura. It's becoming. Okay, so I don't know if that answered your question, but. Sorry, go ahead. Thank you. I mean, I heard you saying Vidyathara. That's why I asked. Oh, okay. My bad. Vidyadhra only. Yeah, not Dhara. Yeah. I mean, I was saying, yeah, Vidyadhara and Asura, so two words joined together. Kinnarapsaraso. So again, it's Kinnara Apsara, two words joined together. Kinnarapsaraso Nagan, comma, Sarpan Kim Purusho Ragan, Matru Rakshah Pishachamscha, comma, Preta Bhuta Vinayakan. Kinnarapsaraso Nagan, Sarpan Kim Purusho Ragan, Matru Rakshah Pishachamscha, Preta Bhuta Vinayakan. किन्नराप्सरसो नागान् सर्पान् किं पुरुषो रगान् मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषो रगान् मातृरक्षः पिशाचांश्च प्रेतभूतविनायकान् किन्नराप्सरसो नागान् सर्वान् किं पुरुषोरकान् मातृरक्षः पिशासांश्च प्रेतभूतविनायकान्. And the matru on the double r sound. Matru. Oh, matru. किन्नराप्सरसो नागान् सर्वान् किं पुरुषोरकान् मातृरक्षः पिशासांश्च. Correct, Rajesh? पिशासांश्च प्रेतभूतविनायकान्. Kushmandonmada. Rajesh, sorry. Yeah, question. So the Madr, do we say the U sound or no? It's a r sound. Matru. Okay, my book has Matru. I mean, it's like a double r, right? Because the through, matru in Sanskrit means that circle will go left. The r means the circle is going right. So it's a double circle going to the right side. So just matru only, not u sound there. Okay, thank you. Rajesh, Vinayakan, what is it? Ganapati? And the goblins appadima theriyuma, it's like I don't know like exact meaning, but yeah, no, it's not Ganapati. It's like it's one of the types of preta, bhuta, and the category vara the goblins, like that type. Not into Ganapati, no. Oh, okay. Kushmandonmada Vethalan, comma, Yatu Dhanan Grahanapi, Khagan, Mrigan, Pashun, Vrikshan, comma, Girin Nripa Sarisrupan. Kushmandonmada Vethalan, Yatu Dhanan Grahanapi, Khagan, Mrigan, Pashun, Vrikshan, Girin Nripa Sarisrupan. Kushmandonmadave
कूष्माण्डोन्मादवेतालान् यादुथानान् ग्रहानपि गघान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् कूष्माण्डोन्मादवेतालान् यादुथानान् ग्रहानपि गघान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् कूष्माण्डोन्मादवेदालान् यादुदानान् गृहानपि गहान् मृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् And the first line, last word, grahanapi. Grahanapi, okay. Kushmandanmadavedalan yadudanan grahanabi gahan mृगान् पशून् वृक्षान् गिरीन् नृपसरीसृपान् द्विविधाश् चतुर्विधा येन्ये द्विविधाश् चतुर्विधा येन्ये जल स्थल नभौकसः कुशला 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 अकुशला 2 words there कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः द्विविधाश्चतुर्विधा येन्ये जलस्थलनभौकसः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः द्विविधाश्चतुर्विधा येन्ये जलस्थलनौपकसः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः द्विविधाश्चतुर्विधा येन्ये जलस्थलनौपकसः कुशला कुशला मिश्राः कर्मणां गतयस्त्विमाः. And the first line, last word, nabhaukasah. Jalasthalanaupaukasah. You are saying now, it's nabhaukasah. Nabhaukasah. Jalasthalanaupaukasah. Yeah, correct. Sattvam, Rajas, Tama, Iti, comma. Tisras, Sura, Nr, Narakaha. It might be easier to separate it, otherwise it becomes like a tongue twister there. Tisras, Sura, Nr, Narakaha. Tatrap ekaikasho, one word, Rajan, comma. Bhidyante, Gatayas, Tridha. Yadai kaikataroniyabhyam. Even that one you cannot break it. So yadai kaikataroniyabhyam, comma. Swabhava upahanyate. Sattvam rajastamaiti tisras sura nirnarakaha tatrap ekaikasho rajan bhidyante katayastritha yadai kaikataroniyabhyam swabhava upahanyate. तत्त्वं रजस्तम इति तिस्रः सुरनृनारकाः तत्राप्यैककशो राजन् विद्यन्ते गदयस्त्रिधा यदैकैकतरोण्याभ्यां स्वभाव उपहन्यते सत्त्वं रजस्तम इति तिस्रः सुरनृनारकाः यत्राप्यैककशो राजन् विद्यन्ते गदयस्त्रिधा यदैकैकतरोण्याभ्यां स्वभाव उपहन्यते सत्त्वं रजस्तमैति तिस्रः सुरनृनारकाः तत्राप्यकैकशो राजन् विद्यन्ते गदयस्त्रिधा यदैकैकतरोऽन्याभ्यां स्वभाव उपहन्यते सत्त्वं रजस्तमैति तिस्रः सुरनृनारकाः तत्राप्यैकैकशो राजन् विद्यन्ते गदयस्त्रिधा यदैकतरोऽन्याभ्यां
स्वभावो उपहन्यते. So just explaining that the Sura, which is referring to the gods or demigods, Nr, which is referring to the humans, and Narakaha, which is referring to the people who are in the lower levels. It's, I think, at the end of the day, he's saying it's only a different combination of the Sattvam, Rajas, Tamas gunas. So the three gunas, depending on the combination, proportionate that you have of each of it, you will fall into one of these categories, which then influences your habits and behaviors. Sa evedam jagadhata, Bhagavan dharma rupa dhrikar pushnati stapayan vishwam, tiryang nara suratmabihi. Sa evedam jagadhata Bhagavan dharma rupa dhrikar pushnati stapayan vishwam tiryang nara suratmabihi. स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णादि स्थापयन् विश्वं तिर्यं नरसुरात्मभिः स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णादि स्थापयन् विश्वं तिर्यं नरसुरात्मभिः स एव तं जगत्तादा भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं दिव्यं नरसुरात्मभिः स एव तं जगत्तादा भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं दिव्यं नरसुरात्मभिः अतः कालाग्नि रुद्रात्मा, यत् सृष्टम इदमात्मनः, you can break it that ma, सृष्टम इदमात्मनः सन्नियच्छति कालेन, घनानीकम इवानिलः. If you want to break it, you can break it that ma, घनानीकम इवानिलः. Or you can say it together, घनानीकम इवानिलः. ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः. ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः. ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकमिवानिलः. ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकम् इवानिलः. ततः कालाग्निरुद्रात्मा यत् सृष्टमिदमात्मनः सन्नियच्छति कालेन घनानीकम् इवानिलः. The last line, the ni is there, right? It's a long e. So if you say Gananikam Ivanilaha. Oh, Samniyachati Kalena Gananikam Ivanilaha. Correct. It'll land correct. Ittam Bhavena Katito, Bhagavan Bhagavatamaha Netham Bhavena Hiparam, Drashtum Arhanti Surayah. Ittam bhavena katito Bhagavan Bhagavatamaha Netham bhavena hiparam drashtumarhanti surayah. Ittam bhavena katito Bhagavan Bhagavatamaha Netham bhavena hiparam drashtumarhanti surayah. Ittam bhavena katito Bhagavan Bhagavatamaha Netham bhavena hiparam drashtumarhanti surayah. Ittam bhavena katito Bhagavan Bhagavatamaha Netham bhavena hiparam drashtumarhanti surayah. Last drashtumarhanti. Oh, drashtumarhanti. Ittam bhavena katito Bhagavan Bhagavatamaha Netham bhavena hiparam drashtumarhanti surayah. The meaning of the dhru you are saying is drashtumarhanti. Oh, okay. Netham bhavena hiparam
दृष्टुमर्हन्ति इति द्रा द्रा DHRA द्रष्टुम् अर्हन्ति द्रष्टुमर्हन्ति ओके न करेक्ट द्रष्टुम् नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्व प्रेषिदे प्रेतिषेधार्थं कर्तृत्व प्रेतिषेधार्थं माययारोपितम् it's मायया आरोपितम् but that S symbol is there so say the whole word together माययारोपितं हि तत् ராஜேஷ் அங்க வந்து கர்த்தித்வ பிரதிஷோதார்த்தம்னு இருக்கு. Yeah. I have shade Ours is also the pradishedhartham. प्रतिषेधार्थम பிரே இல்ல பிரர்க். प्रतिषेधार्थम Okay. Okay, thank you, Yeah. Rajesh. maybe I said something wrong प्रतिषेधार्थम okay नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्व प्रतिषेधार्थं माययारोपितं हि तत् नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अस्य कर्माणि जन्मातौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् नास्य कर्मणि जन्मातौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृत वैकृताः अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृत वैकृताः अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्रकृतवैकृताः प्राकृतवैकृताः अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधिः साधारणो यत्र सर्गाः प्राकृतवैकृताः परिमाणं च कालस्य कल्पलक्षण विग्रहं यथा पुरस्तात् व्याख्यास्ये पाद्मं कल्पमतो शृणु परिमाणं च कालस्य कल्पलक्षण विग्रहं यथा पुरस्तात् व्याख्यास्ये पाद्मं कल्पमतो शृणु परिमाणं च कालस्य कल्पलक्षण विग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्मं कल्पमतो शृणु परिमाणं च कालस्य कल्पलक्षण विग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्मं कल्पमतो शृणु परिमाणं स कालस्य कल्पलक्षण विग्रहं यदा पुरस्तात् व्याख्यास्य पाद्मं कल्पमतो शृणु परिमाणं स कालस्य कल्पलक्षण विग्रहं यदा पुरस्तात् व्याख्यास्य पाद्मं कल्पमतो शृणु. And the third line, Shriram, Vyakyasye, last letter. यदा पुरस्तात् व्याख्यास्ये. शौनक उवाच यदाह नो भवान् सूत क्षत्ता
Bhagavatottamaha Chachara Tirthani Bhuvaha. That is, we'll put a visarga comma, Bhuvaha. Tyaktva Bandhun Sudustyajan. Shaunaka uvacha Yadahano Bhavan Suta Kshatta Bhagavatottamaha Chachara Tirthani Bhuvaha Tyaktva Bandhun Sudustyajan. Rajesh, the first one, is there a visarga after Suta? Or No, just Sutta only. okay. Shaunaka uvacha Yadahano Bhavan Suta Kshatta Bhagavatottamaha Chachara Tirthani Bhuvaha Tyaktva Bandhun Sudustyajan. Shaunaka uvacha Yadahano Bhavan Suta Kshatta Bhagavatottamaha Chachara Tirthani Bhuvaha Tyaktva Bandhun Sudustyajan. Saunaka uvacha Yadahano Bhavan Suta Kshatta Bhagavottamaha Bhagavatottamaha. Bhagavata Uttamaha. Rendu word. Bhagavatottamaha. Chatta Bhagavatottamaha Chasara Tirthani Bhuvaha Tyaktva Bandhun Sudustyajan. Saunaka uvacha Yadahano Bhavan Suta Chatta Bhagavatottamaha Chasara Tirthani Bhuvaha Tyaktva Bandhun Sudustyajan. Putra Kausharaves Tasya, Samvadodhyatma. That's one word. Samvadodhyatma Samshritaha Yadva Sa Bhagavans Tasmai, Prishtas Tattvam Uvachaha. Kutra Kausharaves Tasya Samvadodhyatma Samshritaha Yadva Sa Bhagavans Tasmai Prishtas Tattvam Uvachaha. Putra Kausharyavestasya Samvadodhyatma Samshritaha Yadvasa Bhagavan Tasmai Prishtastatvamuvachaha. Putra Kausharyavestasya Samvadodhyatma Samshritaha Yadvasa Bhagavan Tasmai Prishtastatvamuvachaha. Samuchichi, that third line, right? That Bhagavan, that word, it's Bhagavams, the im and the is there. Now, the im and the is typically, when you are pausing there, it becomes a in. Okay. But because we are not pausing there, it will still remain a im and a is. So Yadvasa Bhagavams Tasmai. Bhagavams Tasmai. Correct. Im is two sounds coming there. But if you're just saying that word individually, you're right. It is just Bhagavan. In. It will become in at that point. Okay. Thank you. Putra Kausharavestasya Samvadodhyatma Samsritaha Yatvasa Bhagavan Tasmai Prishtastatva Uvashaha. Putra Kausharavestasya Samvadodhyatma Samsritaha Yatvasa Bhagavan Tasmai Prishtastatva Uvashaha. The word Tattvam Uvacha. Two words. Tattvam Uvacha. Tattvam Uvacha. Okay. Now the Yatvasa Bhagavan Tasmai Prishtastatvam Uvacha. Yeah. Bruhi na tadidam saumya, vidurasya vicheshtitam bandhu tyaga nimittam cha, tathaiva gatavan. One word. Tathaiva gatavan punaha. Bruhinastaditam saumya vidurasya vicheshtitam bandhu tyaga nimittam cha, tathaiva gatavan punaha. Bruhinastadidam saumya vidurasya vicheshtitam bandhutyaga nimittam cha tadaiva gadavan punaha. Bruhinastadidam saumya vidurasya vicheshtitam bandhutyaga nimittam cha tadaiva gadavan punaha.
रूहिणस्तदितं सौम्य विदुरस्य विशेषितं बन्धुत्यागनिमित्तं च तदैवागतवान् पुनः रूहिणस्तदितं सौम्य विदुरस्य विशेषितं बन्धुत्यागनिमित्तं च तदैवागतवान् पुनः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये one word तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तद्वोभिधास्ये शृणुत राज्ञः प्रश्नानुसारतः सूत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन् महामुनिः तत्त्वोपिदास्ये शृणुत राज्ञः प्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः। Say it again or one time. इति श्रीमद्भागवते महापुराणे சாஹஸ்யாம் அது வந்து அந்த இது ரு சவுண்ட் மாதிரி சாஹஸ்யாம். इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां परमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम दशमोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवन स्मरणं गोविंदा गोविंदा। सद्गुरुनाथ महाराज की जय। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। So in our journey of going to graduating from 12th grade in high school, if you think of it that way, we finished second grade successfully right now, still in elementary school, but finished second grade, that's still good. That's great. We want to get to 10th grade, Rajesh. Thank you. What is Thank it? you. Sorry, somebody is saying something. That's just kind of saying 10th grade. I was saying I want to get to 10th grade. In India, 10th grade is very important, right? So it's going to be a complex 10th grade. But right now, we're still in elementary school. The 10th grade to pass. So, So anyway, okay, all right. Thank you so much, Rajesh. board exam wingo. Taking the class. So next week, I'm not sure how many are going to join. I won't be able to come, but if enough people are joining, you can just probably do a review session if people are joining. So I'll just post it in the group to see how many are available. And if people are available, then you can just probably do a review. You guys can just meet up and do a review if enough people are joining. Okay. How is your pilgrimage going on, Rajesh? In pilgrimage, only it starts. January 1st is when it starts. Okay. Okay, thank you. Thank you, Rajesh. Happy New Year. Happy New Year. Happy New Year. Welcome to the club. கண்ணாடி போட்டுட்டு பார்த்தேன். I was happy, Rajesh.
joined our இல்ல, இல்ல, இங்க ஒரே light சந்தோஷம் பிரியாக்கு நம்மளாட்ட ஒருத்தர் வந்துட்டாரு. light is very dim here, right, in the room. So in the text வந்து கண்ணாடி போட்டுக்காம தெரிய மாட்டேங்குது. And once you put கண்ணாடி for 30 minutes and remove it, I can't see any words. You know. correct, yeah. So anyway. அப்பா யாரோ நம்மள மாதிரி ஒருத்தர் கஷ்டப்படுறாங்க. Welcome to the club, right? Anyway. Okay, bye everyone. Okay, thank you. Rajesh, happy Good New night. Year. Thank you, Rajesh. Happy New Year, everybody. Happy New Year. Happy New Bye. Year.